न मन्त्रं नो यन्त्रं तदपि च न जाने स्तुतिमहो। न चावानं ध्यानं तदपि च न जाने स्तुतिकथाः। न जाने मुद्रास्ते तदपि च न जाने विलपनम्। परं जाने मातः त्वदनुसरणं केशहरणम्। विधेरज्ञानेन द्रविणविरहेणालसतया विधेया शक्यत्वा तव चरणयोर्याच्युतिरभूत्। तदेतत् क्षन्तव्यं जननि सकलोद्धारिणि शिवे। कुपुत्रो जायेत क्वचिदपि कुमाता न भवति। पृथिव्यां पुत्रास्ते जननि बहवः सन्ति सरलाः। परं तेषां मध्ये विरल।